वामाङ्कास्थितजानकी परिलसत्कोदण्डदण्डं करे चक्रं चोर्ध्वकरेण बाहुयुगले शङ्खं शरं दक्षिणे बिभ्राणं जलजातपत्रनयनं भद्राद्रिमूर्धस्थितं केयूरादिविभूषितं रघुपतिं सौमित्रियुक्तं भजे श्रीमच्चन्दनचर्चितोन्नतकुचव्यालोलमालाङ्कितां ताटङ्कद्युतिसत्कपोलयुगळां पीताम्बरालङ्कृतां काञ्चीकङ्कणहारनूपुरलसत्कल्याणदामान्वितां श्रीवामाङ्कगतां सरोरुहकरां सीतां मृगाक्षीं भजे द्विभुजं स्वर्णवपुषं पद्मपत्रनिभेक्षणं धनुर्बाणधरं धीरं रामानुजमहं भजे कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमाह्निकम् कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमाह्निकम् उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वजा उत्तिष्ठ कमलाकान्ता त्रैलोक्यं मङ्गलं कुरु उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वजा उत्तिष्ठ कमलाकान्ता त्रैलोक्यं मङ्गलं कुरु वन्दे श्रीरघुनन्दनं जनकजानेत्रासिताम्भोरुहं प्रालेयाम्बुमनल्पमञ्जुलगुणं पद्मासनोद्भासिनं चक्राब्जेषु शरासनानि दधतं हस्तारविन्दोत्तमै श्रीमन्मारुतिपूजिताङ्घ्रियुगलं भद्राद्रिचिन्तामणिं श्रीरामचन्द्रवरकौमुदिभक्तलोक कल्पाख्यवल्लरि विनम्रजनैकबन्धो कारुण्यपूरपरिपूरितसत्कटाक्षे भद्राद्रिनाथ दयिते तव सुप्रभातम् अम्लानभक्तिकुसुमामलिनाः प्रदीपाः सौधाञ्जयत्यविरला गुरुधूमराजिः नाकं स्पृशन्ति धरणीसुरवेदनादाः भद्राद्रिशेखर विभो तव सुप्रभातम् सान्द्रोडुरम्य सुशमान विभाति राजा दीनो यथा गतवसुर्मलिनान्तरङ्गः दैन्यं गता कुमुदिनी प्रियविप्रयोगात् भद्राद्रिशेखर विभो तव सुप्रभातम् पूर्वाद्रिपीठमधितिष्ठति भानुबिम्बं गाढं प्रयाति तिमिरं ककुभः प्रसन्नाः त्वत्स्वागतं खगरुतैः कथयन्ति मन्द्रं भद्राद्रिशेखर विभो तव सुप्रभातम् आदित्यलोलकरलालनजातहर्षा सा पद्मिनी त्यजति मासकृदास्य मुद्रां भृङ्गावळी विशति चाटुवचा सरोजं भद्राद्रिशेखर विभो तव सुप्रभातम् प्रालेयबिन्दुनिकरा नवपल्लवेषु बिम्बाधरे स्मितरुचिं तव संवदन्ति आयान्ति चक्रमिथुनानि गृहस्थभावं भद्राद्रिशेखर विभो तव सुप्रभातम् आनेतुमास्य पवनं तव सत्सुगन्धी माल्यानि जाति कुसुमानि सरोरुहाणि आमर्दयन् सुरभिगन्धमहोभिवाति भद्राद्रिशेखर विभो तव सुप्रभातम् गोपीकराकलितमन्थनरम्यनादाः गोपालवेणुनिनदेन समं प्रवृत्ताः धुन्वन्ति हंसमिथुनानि तुषारपक्षान् भद्राद्रिशेखर विभो तव सुप्रभातम् स्तम्भे रमा उभयपक्षविनीतनिद्राः
कर्षन्ति ते कलितघीङ्कृतिशृङ्खलानि वाहामुखोष्ममलिनीकृतसैन्धवांशाः भद्राद्रिशेखर विभो तव सुप्रभातम् श्रीवन्दिनस्तव पठन्ति च मञ्जुकण्ठैः रम्यावधानचरितान्यमृतोपमानि मन्द्रं नदन्ति मुरजा शुभशङ्खनादैः भद्राद्रिशेखर विभो तव सुप्रभातम् उत्तानकेतनरधारवयो महेशाः शुद्धोक्षवाहनगता वसवोऽपि सिद्धाः द्वारे वसन्ति तव दर्शनलालसास्ते भद्राद्रिशेखर विभो तव सुप्रभातम् चक्राङ्गवाहविधिरेश सुरेश्वरोऽयं देवर्षिभिर्मुनिगणैः सह लोकपालैः रत्नोपदाञ्जलिभरोऽभिमुखं समास्ते भद्राद्रिशेखर विभो तव सुप्रभातम् दातुं भवान् विविधगोधनरत्नपूगान् आलोकनाय मुकुरादिशुभार्धपुञ्जान् आदाय देहलितले त्रिदशानिषण्णाः भद्राद्रिशेखर विभो तव सुप्रभातम् गोदावरी विमलवारि समुद्भवानि निर्हारि पुष्पविसराणि मुदाहरन्तः शुश्रूषया तव बुधाः प्रतिपालयन्ति भद्राद्रिशेखर विभो तव सुप्रभातम् एलालवङ्गवरकुङ्कुमकेसराद्यैः पुन्नागनागतुलसीवकुलादिपुष्पैः नीतासुतीर्थकलशा अभिषेचनाय भद्राद्रिशेखर विभो तव सुप्रभातम् कस्तूरिकासुरभिचन्दनपद्ममालाः पीताम्बराच तडिदाभमनल्पमूल्यं सज्जीकृतानि रघुनायकमञ्जुलानि भद्राद्रिशेखर विभो तव सुप्रभातम् केयूरकङ्कणकलापकिरीटदेव चन्दाङ्गुलीयकमुखानवरत्नभूषाः राजन्ति तावकपुरोरविकान्तिकान्ताः भद्राद्रिशेखर विभो तव सुप्रभातम् गोदावरी सलिलसम्प्लवनिर्मलाङ्गाः दीपोध्वपुण्ड्रतुलसीनलिनाक्षमालाः श्रीवैष्णवास्तव पठन्ति विबोधगाथाः भद्राद्रिशेखर विभो तव सुप्रभातम् स्वर्लोकवारवनिताः सुरलोकतोमी सा पद्मिनी त्यजति मासकृदास्य मुद्रां भृङ्गावळी विशति चाटुवचा सरोजम् भद्राद्रिशेखर विभो तव सुप्रभातम् प्रालेयबिन्दुनिकरा नवपल्लवेषु बिम्बाधरे स्मितरुचिं तव संवदन्ति आयान्ति चक्रमिथुनानि गृहस्थभावम् भद्राद्रिशेखर विभो तव सुप्रभातम् आनेतुमास्य पवनं तव सत्सुगन्धी माल्यानि जाति कुसुमानि सरोरुहाणि आमर्दयन् सुरभिगन्धमहोभिवाति भद्राद्रिशेखर विभो तव सुप्रभातम् गोपीकराकलितमन्थनरम्यनादाः गोपालवेणुनिनदेन समं प्रवृत्ताः धुन्वन्ति हंसमिथुनानि तुषारपक्षान् भद्राद्रिशेखर विभो तव सुप्रभातम् स्तम्भे रमा उभयपक्षविनीतनिद्राः कर्षन्ति ते कलितघीङ्कृतिशृङ्खलानि वाहामुखोष्ममलिनीकृतसैन्धवांशाः भद्राद्रिशेखर विभो तव सुप्रभातम् श्रीवन्दिनस्तव पठन्ति च मञ्जुकण्ठैः रम्यावधानचरितान्यमृतोपमानि मन्द्रं नदन्ति मुरजा शुभशङ्खनादैः भद्राद्रिशेखर विभो तव सुप्रभातम्
उत्तानकेतनरधारवयो महेशाः शुद्धोक्षवाहनगता वसवोऽपि सिद्धाः द्वारे वसन्ति तव दर्शनलालसास्ते भद्राद्रिशेखर विभो तव सुप्रभातम् चक्राङ्गवाहविधिरेश सुरेश्वरोऽयं देवर्षिभिर्मुनिगणैः सह लोकपालैः रत्नोपदाञ्जलिभरोऽभिमुखं समास्ते भद्राद्रिशेखर विभो तव सुप्रभातम् दातुं भवान् विविधगोधनरत्नपूगान् आलोकनाय मुकुरादिशुभार्थपुञ्जान् आदाय देहलितले त्रिदशानिषण्णाः भद्राद्रिशेखर विभो तव सुप्रभातम् गोदावरी विमलवारि समुद्भवानि निर्हारि पुष्पविसराणि मुदाहरन्तः शुश्रूषया तव बुधाः प्रतिपालयन्ति भद्राद्रिशेखर विभो तव सुप्रभातम् एलालवङ्गवरकुङ्कुमकेसराद्यैः पुन्नागनागतुलसीवकुलादिपुष्पैः नीतासुतीर्थकलशा अभिषेचनाय भद्राद्रिशेखर विभो तव सुप्रभातम् कस्तूरिकासुरभिचन्दनपद्ममालाः पीताम्बराचतडिदाभमनल्पमूल्यं सज्जीकृतानि रघुनायकमञ्जुळानि भद्राद्रिशेखर विभो तव सुप्रभातम् केयूरकङ्कणकलापकिरीटदेव चन्दाङ्गुलीयकमुखानवरत्नभूषाः राजन्ति तावकपुरोरविकान्तिकान्ताः भद्राद्रिशेखर विभो तव सुप्रभातम् गोदावरी सलिलसंप्लवनिर्मलाङ्गाः दीपोध्वपुण्ड्रतुलसीनलिनाक्षमालाः श्रीवैष्णवास्तव पठन्ति विबोधगाथाः भद्राद्रिशेखर विभो तव सुप्रभातम् स्वर्लोकवारवनितासुरलोकतोमी रम्भादयो विमलमङ्गलकुम्भदीपैः सङ्घीभवन्ति भवदङ्गणपूर्वभागे भद्राद्रिशेखर विभो तव सुप्रभातम् सीताप्रवालसुमनोहरपाणियुग्मसंवाहितात्मपदपङ्कजपद्मनेत्र सौमित्रिसादरसमर्पितसौम्यशय्य भद्राद्रिशेखर विभो तव सुप्रभातम् श्रीशेषतल्पशरणागतरक्षकार्कवंशे निशाचरवधाय कृतावतार पादाब्जरेणुहृतगौतमदारशाप भद्राद्रिशेखर विभो तव सुप्रभातम् पाठीनकूर्मकिटिमानुषसिंहवेश कुब्जावतार भृगुनन्दन राघवेन्द्र तालाङ्ककृष्णयवनान्तकबुद्धरूप भद्राद्रिशेखर विभो तव सुप्रभातम् ब्रह्मादिसर्वविबुधांस्तव पादभक्तान् सम्फुल्लतामरसभासुरलोचनाद्यैः आनन्दयस्वरिपुशोधनचापधारिं भद्राद्रिशेखर विभो तव सुप्रभातम् तल्पं विहाय कृपया वरभद्रपीठम् आस्थाय पूजनमशेषमिदं गृहीत्वा भक्तानशेषभुवनानि च पालयस्व भद्राद्रिशेखर विभो तव सुप्रभातम् कुन्दसुन्दरदन्तपङ्क्तिविभासमानमुखाम्बुजम् नीलनीरदकायशोभितजानकीतटदुज्ज्वलम् शङ्खचक्रशरासनेषु विराजमानकराम्बुजम् भद्रभूधरशेखरं प्रणमामि रामसुधाकरम् अब्जसम्भव शङ्करादिभिरर्चिताङ्घ्रिपयोरुहम् मेरुनन्दन भद्रतापसमानसाब्जदिवाकरम्
नम्रभक्तजनेष्टदायकपद्मपीठसमास्थितं गौतमीक्षणलालसं प्रणमामि रामसुधाकरम् भीतभानुतनूभवार्तिनिवारणातिविशारदम् पादनम्रविभीषणाहितवैरिराज्यविभूतिकम् भीमरावणमत्तवारणसिंहमुत्तमविक्रमम् भद्रभूधरशेखरं प्रणमामि रामसुधाकरम् घोरसंसृतिदुस्तराम्बुधिकुम्भसम्भवसन्निभं योगिबृन्दमनोरविन्दसुकेसरोज्ज्वलषट्पदम् भक्तलोकविलोचनामृतवर्तिकायितविग्रहम् भद्रभूधरशेखरं प्रणमामि रामसुधाकरम् भूसुताचिररोचिषं वरसत्पथैकविहारिणं तापनाशनदीक्षितं नतचातकावलिरक्षकं चित्रचापकृपाम्बुमण्डलनीलविग्रहभासुरं भद्रभूधरशेखरं प्रणमामि रामपयोधरम्